शुक्रं वरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते व्यासं वसिष्ठनप्तारं शक्तेोत्तमकल्मषम् पराशरात्फलं वन्दे शुककाकं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे, विष्णवे प्रभविष्णवे श्रीवैशम्पाय न उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिरं वाच किमेकम् दैवतं लोके किं वाप्येकम् परायणम् सुवन्तमच्चन्त प्राप्नुयुर्माण वा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मो वाच जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् सुवन्नाम सहर्ेण पुरुषस्त ततोत्थितः तमेव चयन् नित्यम् भक्त्या पुरुषमव्ययम् ध्यायम् स्तुवन् नमस्यम् शयजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् श्लोकाध्यक्षम् स्तुवन् सर्वदुःखातिगो भवेन् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् श्लोकनाथम् महद्भूतम् सर्वभूतभवद्भवम् केष मे सर्वधर्माणाम् धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षम् तवैरत्यैन्न सदा परमम् यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमम् यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूता भूतानाम् यो मे हिया यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयन् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूते ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः छन्दो तथा देवो भगवान् देवकी सुपः अमुतांशोद्भवो बीजम् शक्तिर्देवकी नन्दनः कृतामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभुविष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकीनन्दनश्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः धर इत्यत्र रक्षोभ्य इति नेत्रम् कृतामासामजस्वामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकार इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्रनाम ज विनियोगः जानम् श्रीयोगङ्गस्व देशे शुचिमणि विरच्चैकते मौक्तिकाना माला सुप्तासनस्य स्फटिक मणिनिभैर्मक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरभ्रैरुपरि विरचितैर्मुक्तभीष आनन्दीन पुण्यादरिणैन गदा शङ्ख पाणि मुकुन्दः भूःपादौ यस्य नाभिर्वीरतुरनिलश्चन्द्रसूव्यौ च नेत्रे कन्नावाशा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थम् यस्य विश्वम् सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रम् रं रम्यते तम् त्रिभुवनवपुषुम् विष्णुमीशम् नमामि ॐ नमो भगवते वासुदेवाय शान्तारम् भुजल शयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशं मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनं योगिभिध्यानगम्यम् वन्दे विष्टुम् भव सर्वलोकैकनाथम् मेघश्यामम् कीतकौशेयवासम् श्रीवत्साङ्कं कुभोद्भासिताङ्गम् पुण्योपेदम् पुण्डरीकाय दाक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् नमस्तमस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसि हारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहासनोत्तरी आसीनवम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् ऋक्मिणी सत्यभामाभ्यां च हितं कृष्णमश्रे विश्वं विष्णुर्वशत्कारो नृषत्कारो भूतभव्यभवत् प्रभुः भूतदृग्भूतमृद्भावो भूतात्मा भूता भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेत प्रधानपुरुषेश्वरः नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वशिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भव भक्ता प्रभव प्रभुरीश्वरः स्वयम्भूष्यम्बुरादित्यः पुष्कराक्षोमः स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषि केश विश्वकर्मा मनुस्पष्टास्थविष्ठस्थविरोद्ध्रुवः अग्राशैशाश्वत कृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिकुब्धाम पवित्रम् मङ्गलम् परम् ईशानप्राणरप्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगद्भो भूगद्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराध्यकृतिरस्मवान् सुरेशः शरणम् शर्म विश्वरेत प्रजा भवः अधः संवत्सरोव्यालप्रत्ययः सर्वदर्शनः अजत् सर्वेश्वरः सिद्धसिद्धिः सर्वादिरच्युतः कृशा कपिरमेयात्मा सर्वयोगविः श्रुतः वसुर्वसुमनास्तक्त्य समात्मा संविदस्तमः अमोघः पुण्डरीकाक्षो वृष वृषाकृतिः रुद्रो बहुशिराव भ्रुर्विश्वयोनिःश्रुचिश्रवाः अमृतशाश्वतस्थानुर्वरालोहो महतपाः सर्वदः सर्वविद्वानुर्विश्वरविक्रमिः लोकाध्यक्षस्सुराध्यक्षो धर्माध्यक्ष कृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः जिजः अनभो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु रमोघुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मानि यमो यमः स्वेद्यो वैद्यस्तदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर् महावीर्यो महाशक्तिर्मद्युतिः महा अनिर्देश्य वपुश्रीवानमे अनि आत्मा महादृभि महे श्वासो मही भक्तः श्रीनिवासस्ततिः अनिरुद्धरानन्दो गोविन्दो गोविदम्पतिः मरिचिद्दमनोऽहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्सु तपः पद्मनाभप्रजापतिः अमृत्युः सर्वदृक्सिंहत्सन्धाता सन्धिमान् स्थिरः अजो दुर्मश्चास्ता विश्रुदात्मा सुरारिः गुरुगुरुतमो धाव सत्यस्तपराक्रमः निमिटो निमिट सग्वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षत्सहस्रपाद आवर्तनो निवृत्तात्मा संवृतस्सम्प्रमर्दनः अगस्तंवत्तकोगन्धिरहिरोधरणीधरः सुप्रसादप्रसन्नात्मा विश्वभुक् विभुः तत्सत्ता सृतत्साधु जन्धुर्नारायणो नरः असंख्येयोप्रमेयात्मा विशिष्टशिष्टकृत्रुजिः सिद्धार्थ सिद्धसङ्कल्पसिद्धिसिद्धि साधनः वृषाधि वृषभो विष्णुर् वृषपर्वा वृषोदरः स्वध्वनो वर्धमानश्च विविक्त सुभुजो दुर्धरो वाग्नी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपश्युपि विष्टप्रकाशनः ओजस्तेजोऽः प्रकाशात्मा प्रतापणः सिद्धस्पष्टाक्षरो मंसश्चन्द्राम् शुभास्तर द्युतिः अमृतांशुद्भवो भानुश्च बिन्धुः सुरेश्वरः औषधम् जग तत्सेतु सत्यधर्मपराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृत्तान्तः कामः कामप्रदप्रभुः युगादिकृद्युगाभक्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्ट शिष्टे च शिखन् जी जघुषो भृषः क्रोधः क्रोध कृतविश्वबाहुर्महीधरः अच्युतप्रतिथ प्राणप्राणदोवासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्दकन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजिदेवः पुरन्दरः अशोकस्तारणस्तार शूरश्शौरिर्जनेश्वरः अनुकूलश्च तावत्त पद्मीपद्मनिभेक्षणः पद्मनाभोरनिन्दाक्षः पद्मगर्भः शरीरभृत् महद्भिवृद्धो वृद्धात्मा महाक्षोगरुणध्वजः अतुलशरभो भीवः समयज्ञो हरिधरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः तिक्षरो रोहितो मार्गो महीधरो महाभागो वेगवानविदाशनः उद्भवः क्षोभणो देवः श्रीगद्भक्तरणेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानस्संस्थानस्थानरोद्धुवः परधिपरमस्पष्टतुष्टपुष्टशुभेक्षणः रामो विरामो विरतो मार्गो नेयोनयोनयः ने ने वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राणप्राणदप्रणवपतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरघोक्षयः ऋतुस्तु दर्शनकार परमेष्ठीपरिग्रहः उग्रसंगत्तरो दक्षो विश्रामो विश्वदक्षिणः रितारस्थावरस्थानुप्रमाणम् बीजमव्ययम् अथो नो महाकोशो महाभोगो महाधनः अनिर्विन्यस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्ररे निर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञैज्यो मेज्ञश्च क्रतुस्सत्वं तदाङ्गलिः सर्वदर्शी विमुक्तात्मा सर्वज्ञोद्यानमुत्तम् सुव्रदस् सुमुखः सूक्ष्म सुघोषस् सुखरसु हृदि मनोहरोधितक्रोधो वीरबाहूर्विदारणः स्वापन स्ववशो व्यापीनैतात्मा नैत कर्म हृदि वक्तलो वक्तलो वक्त्री रक्तगर्भो धनेश्वरः अविज्ञाता कुब्धर्म दृग्धर्मी तदक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता श्रुतलक्षणः गभस्तिरे निस्तसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः पुत्ररो गोपतिर्गोप्ताज्ञानः सोमपोमृत सत्सोक्पुरु सत्तमः विनयो जय सत्यसन्धो दार्हस्तात्मसम्पतिः जीवो विनयि दासाक्षी मुकुन्दो निरविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्घ महार्घस्वाभाव्यो धिरामित्र प्रमोदनः आनन्दोनन्दनो नन्द सत्यधर्मात्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिवरत्रिदशाध्यक्षो महाशृङ्गकृतान्तकृते महावराहो गोविन्द सुषेणः कनकङ्गनी सुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः मेधास्वाङ्गो जिरकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनोः भगवान् बलहानन्दी वरमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गति सप्तमः सुधन्वा दिवस्पृक् सर्व दृस्यातो वाचस्पतिरयो निजः कृता मातापदसाम निर्वाणम् भेषयम् भृषज संन्या च वृक्षमश्शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गशान्ति दक्षिष्टा कुमुद कुवलेशयः गोहितो गोप देवोक्ता गो वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तास्म संक्षे प्राक्षेमकृत् शिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीर श्री श्रीनिवास श्रीनिधि श्रीनिभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गश्च आनन्दो नन्दिर्ज्योतिर्गणेश्वरः विजिदात्पा विधेयात्सा तत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अत्युष्मानश्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्युम् नोपितविक्रमः कालनेमिनिहा वीर शौरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवक्केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म नृद्ब्रह्म ब्रह्म ब्रह्म निवर्धनः ब्रह्म निब्राह्मणो ब्रह्म ब्रह्मज्ञो ब्राह्मण प्रियः महाकमो महाकर्मा महातेजामहोरगः महाकतुम् महायज्ञ महायज्ञो महाहविः संयस्तव प्रियस्तोत्रम् स्तुतिस्तोकारणप्रियः पूनः पूरयिता पुण्यः पुण्यकीर्तिरणामयः मनोजवस्तीथगरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सज्जति सत्सृतिस्तत्ता सद्भूतिस्तत्परायणः शूरसेनो यदुष् सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासुनिलयो नलः दत्तः दत्पदो धृत्वा दुद्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तिशतमूर्ति शदानः एवो नैकस्थवं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चङ्गनाङ्गली वीरधा वृषभः शून्यो धृता क्षीरजरश्चरः अमाने भारदो मान्यो लोक स्वामी सुमेधा मेधजो सत्यमेधाधराधरः तेनो वृषोद्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैक शृङ्गो गलाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरविक्रमः दुल्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकतारङ्गतन्तुष्टम् सुबध्वनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रक्तनाभः सुलोचनः अतो वाजधनः शृङ्गी जयन्तः सर्वविद्यः सर्ववागीश्वरेश्वरः महाहदो महादर्तो महाभूतो महानिधिः कुमुर कुन्दर कुन्द्र पर्जन्यपावनो निरः अमृताजोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुम्रतसिद्ध शत्रुजिच्छत्रुतापनः व्यग्रोधो दुम् वरोश्चाणूरान्ध्रैषूदनः सहस्राश्चित् सप्तजि खुस्सप्तैः सप्तवाहनः अमूर्तिरन् गोचिन्त्यो भय हृद्भयनाशनः अनुबृधक्त शस्थूरो गुणनिर्गुणो महान् अजदत्स्वधस्वास्य प्राग्वं शोभंशवर्धनः भारभृक्कथितो योगी योगीश सर्वकामदः आश्रम श्रवणः क्षामः सुपर्नो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दयितादमः अपराजितः सर्वसहो नियन्त्राणि नियमो यमः सत्त्वन्तात्विकस्तधर्मपरायणः अभिप्रायप्रिया प्रियकृत्रेतिवर्धनः विहाय च गदि ज्योतिः सुरुचित् कुत भुक् विभुः कविर्विलोचनः <Sess> अनन्तोऽभूत बुद्धोक्ता सुखदो नैकजोऽग्रजः अनिर्विनः सदामर्षी लोकाधिष्ठानमद्भुतः सनात्सनातह तव ता ता कपिलः कपिरं स्वस्ति दत् स्वस्ति कृत् स्वस्ति स्वस्ति दक्षिणः अरोगः कुण्डली चक्री विक्रम यूर्जितजासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरप्रेषरो दक्षो दक्षिणः क्षमिणां ऋदोत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्रकाशनः वीरः आरक्षण सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा गिरिजोऽग्यादिजोजिजः अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरङ्गरः जननो जन जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वरसत्त्वसाचार प्राणरप्रणवप्रणः प्रमाणम् प्राणनिलय प्राणभृत्राणजीवनः सत्त्वम् तत्त्वविदेकात्मा विदेकात्मा जन्ममुच्युजरातिदः भूर्भुवस्वस्तरुत्तार सविताप्रवितामहः यज्ञो यज्ञपदिर्यज्ञवा यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्यज्ञ कृत्यज्ञी यज्ञभुव्यज्ञसाधनः एव च आत्मयो निः जातो वैखानः सामगायनः देवकीनन्दन स्रष्टाक्षितीश पापनाशनः शङ्ख बृन्दकीचक्रीशाङ्गधन्वा गदाधरः तथाङ्गपानि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधो न इति परमाली गजीशाङ्गी शङ्खी चक्री च श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतुमाली गजीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु पलमाली गरीशाङ्गी शङ्खीचक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इदम् कीर्तनी यस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानामशेषेण प्रकीर्तितम् य इदम् श्रूयाम् नित्यम् यश्चापि परिकीर्तये न शुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्त ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यभरक वृद्धस्य क्षुद्र सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी शास्त्रमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी च प्रिया प्रयाम् भक्तिमान्य स दोत्थाय सहस्रम् वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलम् याति प्राधान्यमेव च अजरां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वराप्नोति वीर्यम् तेजश्च विन्दति भवस्य रोगोद्युतिमान् भररूपगुणान्वितः रोगातो मुच्यते रोगाद्बद्धो मुच्यत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपणः दुर्गाण्यतितरत्याशु पुरुष पुरुषोत्तमम् सुवन्नाम सहर्षेण नित्यम् भक्तिसमन्वितः वासुदेवाश्र मर्त्यो मत्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा यातिर्ब्रह्मसनातनम् प्र वासुदेव भक्तानामशुभम् विद्यते क्वचित् जन्म मृत्युजराव्याधिभयम् नैवोपजायते इवं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुख क्षान्ति श्रीधृतिस्तुतिकीर्तिभिः न क्रोधो न जमात्तम् न लोभो न शुभामतिः भवन्ति कृतवृण्यानाम् भक्तानाम् पुरुषोत्तमे द्यौतचन्द्राष्टनक्षत्राखं दिशो भूर्महो वासुदेवस्य वीर्येण विदधानि महात्मनः चतुरासुरगन्धर्वम् सयक्षोरजराक्षसम् जगत्पशेवत्ततेदम् कृष्णस्य स चराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वम् तेजोबलम् धुनिः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमम् परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयपितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमम् चेदम् जगन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वम् जनाद् एको विष्णुर्मदद्भूतम् पृथद्भूतान्यनेकषः स्त्री लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुवं व्ययः इमं तव भगवतो विष्णो व्यासेन कीर्तितम् परेत्य इच्छेत् पुरुष श्रेयत् प्राप्तुं सुखानि च विश्वेश्वरमयं देवं जगत प्रभुवव्ययम् भजन्ति ये पुष्कराक्षम् लते यान्ति पराभवम् लते यान्ति पराभवम् उन्नमयति अर्जुनोवाच तद्वपत्रविशालाक्ष पद्मनाभसुरोत्तम भा भक्तानामनुरक्तानाम् त्राता श्री श्रीभगवानुवाच व्योमाम् नाम सहस्रेण स्तोतुमिच्छति पाण्डवा सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयोन्नम इति वासुदेवस्य वासिदम् भुवनत्रयम् सर्वभूतनिवासोऽ वासुदेव नमोस्तुते वासुदेव नमोस्तुतोन्नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते